केन्द्रप्रशासनं कोरोना संक्रमणस्य संभाव्य प्रकोपं विरुध्य सर्वतः सन्नद्धं। सन्नद्धतायाः क्रमे अद्य देशे सर्वत्र चिकित्सालयेषु आकस्मिकाभ्यासस्य आचरणं। केन्द्रीय स्वास्थ्यमन्त्री भारतीय चिकित्सा संघेन सह सम्मिल्य सन्नद्धतायाः वृत्तान्तं परिज्ञातवान्। प्रधानमंत्री नरेंद्र मोदी यूक्रेन देशस्य राष्ट्रपतिना व्लादिमीर जेलेन्स्की इत्यनेन सह दूरभाषेण वार्तालापं कृतवान्। यूक्रेन देशस्य राष्ट्रपतिः G20 इत्यत्र भारताय अध्यक्षतायाः शुभकामनाम् अयच्छत्। प्रधानमन्त्रिणा भारतस्य G20 इत्यस्य अध्यक्षतायां मुख्यप्राथमिकतानां रूपरेखां स्पष्टीकृतवान्। तेलंगाना यात्रायां राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य हैदराबाद स्थितायाः केशव स्मृति शैक्षणिक संस्थायाः छात्रान् संकाय सदस्यान् च संबोधयिष्यति। एतेन सहैव असौ सरदार वल्लभभाई पटेल राष्ट्रियारक्षकाकादमी इत्यत्र सम्प्राप्य भारतीयारक्षिसेवायाः अधिकारिणः संबोधयिष्यति। दिल्ल्युत्तरप्रदेश बिहार सहितेषु उत्तरभारतीयराज्येषु शीतलहर्याः अतिशयेन प्रकोपः। हिमाचल प्रदेश सहितेषु अनेकेषु पर्वतीय क्षेत्रेषु हिमपातः। अनेकेषु राज्येषु तापमानाङ्कनं न्यूनतः न्यूनतरं जायमानम्। संयुक्त राज्य अमेरिका देशे प्रबल हिमपात कारणात् तत्रत्याः जनाः पर्याकुलाः। मृतकानां संख्या तत्र 6। सूचनानुसारं जापान देशस्य बृहत् भागेषु अपि प्रचण्ड हिमपातेन शताधिकगृहेषु विद्युत् विफलता जाता। तत्र आपदा प्रबन्धनाधिकारिणः अपि 17 जनाः मृताः इति सूच्यते। इंग्लिश प्रीमियर लीग इत्यत्र महत्वपूर्णं दिनं ह्यः लिवर्पूल दलम् एस्टना विला इत्येतत् दलम् एकगोलाङ्कविरुद्धं गोलाङ्कत्रयस्य अर्जनेन पराजितवत्। अभिवादे, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतं डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। देशे पुनरपि आवर्तमानं कोरोना विरुद्धं युद्धं प्रपश्यामः चेत् विगत 24 होरासु नूतनानि 96,100 कोरोना संक्रमण प्रकरणानि पञ्जीकृतानि। अधुना संक्रमणात् परं पुनः स्वास्थ्य समवाप्तिमितिः तु प्रतिशतं प्रायः 90 इति अंक्यते। परं जागतिके परिदृश्ये कोरोना रोगस्य पुनरपि भयावहं वृद्धिविषयम् आलक्ष्य भारतीयं केन्द्रप्रशासनं पूर्णतः जागरूकं सत् सर्वाः सज्जाः सम्पादयति। समग्राः सज्जाः निरीक्षितुं किं वा परीक्षितुमपि अद्य देशस्य सर्वेषु चिकित्सालयेषु सम्बद्धस्य आकस्मिकाभ्यासस्य आयोजनं जायेत। ह्यः प्रधानमंत्री नरेंद्र मोदी यूक्रेन देशस्य राष्ट्रपतिना व्लादिमीर जेलेन्स्की इत्यनेन सह दूरभाषेण वार्तालापं कृतवान्। यूक्रेन देशस्य राष्ट्रपतिः G20 इत्यत्र भारताय अध्यक्षतायाः शुभकामनाम् अयच्छत्। प्रधानमन्त्रिणा भारतस्य G20 इत्यस्य अध्यक्षतायां मुख्यप्राथमिकतानां रूपरेखां स्पष्टीकृतवान्, यत्र खाद्योर्जा सुरक्षादिषु विषयेषु विकासशीलदेशानां स्वरः च अन्तर्भवति। द्वौ नेतारौ द्विपक्षीय सहकार्यं सुदृढं कर्तुम् अवसराणां विषये चर्चां कृतवन्तौ। अस्मिन् वर्षे पूर्वं यूक्रेन देशात् प्रत्यागन्तुं प्रवृत्तानां भारतीय छात्राणां शिक्षायाः निरन्तरव्यवस्थां कर्तुं प्रधानमन्त्रिणा यूक्रेन देशीयाधिकारिभ्यः अनुरोधः कृतः आसीत्। यूक्रेन देशे प्रचलति संघर्षस्य विषये अपि द्वयोः नेत्रोः विचारविनिमयः अभवत्। प्रधानमन्त्रिणा पुनः उक्तं यत् द्वयोः पक्षयोः मतभेदस्य स्थायि समाधानम् अन्वेष्टुं पुनः संवादः आश्रयणीयः। प्रधानमन्त्री कस्यापि शान्तिप्रयासस्य भारतस्य समर्थनमपि यूक्रेन देशाय ज्ञापितवान्। अथ च युद्धप्रभावितजनानां सहायतायाः भारतस्य प्रतिबद्धतायाः अपि पुनः पुष्टिं कृतवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य हैदराबाद स्थितायाः केशव स्मृति शैक्षणिक संस्थायाः छात्रान् संकाय सदस्यान् च संबोधयिष्यति। एतेन सह एव सा सरदार वल्लभभाई पटेल राष्ट्रियारक्षकाकादमीं गमिष्यति, यत्र सा भारतीयारक्षिसेवायाः अधिकारी प्रशिक्षुजनान् संबोधयिष्यति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः ह्यः तेलंगाना राज्यस्य 5 दिवसीय यात्राक्रमे श्रीशैलमनगरं प्राप्तवती।
तेलंगाना राज्यपालः तमिलसाई सौदराजनः, आन्ध्रप्रदेशस्य वित्तमन्त्री बुगना राजेन्द्रः अथ अन्ये च अधिकारिणः तत्र राष्ट्रपतेः स्वागतं कृतवन्तः। पश्चात् राष्ट्रपतिः श्रीशैलममन्दिरस्य दर्शनं कृतवती। मन्दिरम् एतत् शिवस्य अतीव प्रसिद्धं मन्दिरं प्रोच्यते। सहैव दक्षिणभारतस्य काशीस्थमन्दिरम् इव अपि एतस्य प्रसिद्धिः अस्ति। राष्ट्रपतेः मन्दिरस्य अधिकारिभिः भव्यं स्वागतं कृतं। ततः राष्ट्रपतिपदासीनया द्रौपदी मुर्मुवर्यया भगवतः मल्लिकार्जुनस्वामिनः सश्रद्धं विशेषपूजनं कृतम्। तदनन्तरं राष्ट्रपतिमुर्मुः प्रसादयोजनायाः अन्तर्गतस्य पर्यटनसौविध्यकेन्द्रस्य उद्घाटनं कृतवती। राष्ट्रपतिः श्रीशैलममन्दिरस्य केन्द्रीयपर्यटनमन्त्रालयस्य प्रसादयोजनायाः अन्तर्गताः विकासपरियोजनाः अपि प्रारब्धवती। हैदराबादस्य हकीमपेट इत्याख्ये वायुसेनास्थानके राष्ट्रपतिमुर्मुवर्यायाः आगमनकाले ताम् उद्दिश्य विशेषसम्माननाचरणमपि जातम्। दिल्ल्युत्तर प्रदेश बिहार सहितेषु उत्तरभारतीयराज्येषु शीतलहर्याः अतिशयेन प्रकोपः दरीदृश्यते। राष्ट्रियराजधानीक्षेत्रे दिल्ल्यां च प्रचलन्ती शीतलहरी घनधूमिका च जनान् व्याकुलान् कुरुतः। पर्वतीयक्षेत्रेषु तावत् निरन्तरहिमपातकारणात् एषु क्षेत्रेषु तापमानाङ्कनं न्यूनतः न्यूनतरं जायमानमस्ति। इदानीं ऋतुविभागेन अपि आगामिदिनेषु उत्तरवर्तिराज्येषु शैत्ये अधिका वृद्धिः स्याद् एव इति ज्ञापितम् अस्ति। प्रधानमन्त्री नरेन्द्र मोदी प्राक्कालिकं नकारात्मकप्रभावोत्पादकवृत्तादिकं विस्मार्य सकारात्मकप्रभावप्रवर्धकान् विषयान् प्रति अवधानं कर्तुम् आगतः अस्ति एषः कालः इत्यावश्यकताम् उज्ज्वलभविष्यनिर्माणम् उद्दिश्य निरूपितवान्। ह्यः नवदिल्ल्यां श्रीगुरुगोविन्दसिंहस्य वीरपुत्रद्वयं नाम जोरावरसिंहं फतेहसिंहं च तदीयहौतात्म्यस्मारके वीरबालदिवसावसरे आयोजिते एकस्मिन् कार्यक्रमे एतत् सर्वम् उक्तवान्। वीर बाल दिवस हमें याद दिलाएगा कि शौर्य की पराकाष्ठा के समय कम आयु मायने नहीं रखती। वीर बाल दिवस हमें याद दिलाएगा कि 10 गुरुओं का योगदान क्या है, देश के स्वाभिमान के लिए सिख परंपरा का बलिदान क्या है। वीर बाल दिवस हमें बताएगा कि भारत क्या है, भारत की पहचान क्या है। तेन उक्तं यत् तदानीं वीरपुत्राणां प्रवीरः पितृवर्यः गुरुगोविन्दसिंहवर्यः औरङ्गजेबस्य क्रूरतायाः भारतपरिवर्तनस्य च तदीयाभिप्रायविरुद्धं दृढतया प्रत्युत्तरं प्रदत्तवान्। एतस्मिन्नेव क्रमे सः भक्तप्रह्लादं, नचिकेतसं, ध्रुवं, लवकुशौ, बलरामं, बालकृष्णं च इत्येतान् बालकाभिप्रेरकान् सर्वान् स्मारं स्मारं विविधोदाहरणपुरस्सरं च विशेषकार्यक्रमगतं स्ववक्तव्यम् उपस्थापितवान्। दुर्भाग्य से हमें इतिहास के नाम पर वो गढ़े हुए नैरेटिव बताए और पढ़ाए जाते रहे जिनसे हमारे भीतर हीन भावना पैदा हो। बावजूद इसके हमारे समाज ने, हमारी परंपराओं ने इन गौरव गाथाओं को जीवंत रखा। साथियों, अगर हमें भारत को भविष्य में सफलता के शिखरों तक ले जाना है तो हमें अतीत के संकुचित नजरियों से भी आजाद होना पड़ेगा।
वीरबालदिवस समाचरणस्य उत्साहः तावत् देशे सर्वत्र दृष्टिङ्गतः। उत्तरप्रदेशस्य, मध्यप्रदेशस्य, उत्तराखण्डस्य च मुख्यमन्त्रिणः वीरबालदिवसावसरीयेषु विभिन्नेषु कार्यक्रमेषु भागं गृहीतवन्तः। तत्र उज्जैननगरे सिक्खसमुदायेन द्विचक्रिकादिचालनपूर्वकम् अपि वीरबालद्वयस्य हौतात्म्यविषये विशेषजागरणं कृतम्। अपरत्र केन्द्रीयः गृहमन्त्री अमितशाहः अपि बाबा जोरावर सिंह, बाबा फतेह सिंह इत्येतौ वीरबालौ तदीयहौतात्म्यविषयोपस्थापनपूर्वकं सश्रद्धं स्मृत्वा सर्वान् अभिप्रेरितवान्। ह्यः पुनरपि कांग्रेस दलाय एका विचित्रा परिस्थितिः जाता। वस्तुतः राहुल गान्धेः भारत जोडो यात्रा इति भारत योजनयात्रा इत्यस्याः क्रमः सम्प्रति दिल्लीनगरे अस्ति। एतस्मिन् क्रमे एतद्दलीयाः नेतारः ससमूहम् अटल बिहारी वाजपेयी वर्यस्य समाधिस्थलं गत्वा श्रद्धाञ्जलिं समर्पितवन्तः। परन्तु एकः कांग्रेस नेता तदीयावमाननां कर्तुम् ऐच्छत्। अतः एतदाधृत्य विवादस्थितिः अवश्यमेव उद्भूता। परन्तु अवधातव्यम् एतत् यत् भारतरत्नोपाधिभूषितः पूर्वप्रधानमन्त्री राजनीतिजगति अजातशत्रुः इति कथ्यते। संयुक्तराज्यामेरिका कनाडा देशयोः निरन्तरं हिमपातः विनाशं जनयति। सूचनानुसारं प्रबलशिशिरकारणात् तत्रत्याः जनाः पर्याकुलिताः। उत्तरतटतः दक्षिणतटपर्यन्तं संयुक्तराज्यामेरिकादेशः हिमपाताधिक्येन सन्त्रस्तः। संयुक्तराज्यामेरिका मेक्सिको सीमप्रदेशे तत्रत्ये फ्लोरिडा राज्ये च प्रबलशैत्यवशात् स्थितिः चिन्तां जनयति। इंग्लिश प्रीमियर लीग इत्यत्र ह्यस्तनं दिनं महत्वपूर्णं सिद्धम्। लिवर्पूल दलं तत्र एस्टन विला इत्येतत् दलम् एकगोलाङ्कविरुद्धं गोलाङ्कत्रयस्य अर्जनेन पराजितवत्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।